What वृक्ष की छाया में वास करने वाली दिव्य देवी वटवासिनी यक्षिणी संतति, सौभाग्य और समृद्धि की साक्षात दायिनी है। आज हम करेंगे उनका यह अत्यंत रहस्यमय और प्रभावकारी मंत्र 108 बार। ओम श्रीं द्रीं वटवासिनी यक्ष कुल प्रसूते what यक्षिणी एहि एहि स्वाहा। यह मंत्र आपके परिवार, संतान, सुख और स्त्रीत्व से जुड़ी शक्तियों को जागृत करता है। तो आइए पूर्ण श्रद्धा और एकाग्रता के साथ इस दिव्य साधना में भाग लें। अपनी संतान, सुख और घर की समृद्धि के लिए यह जप समर्पित करें। साधना। ओम श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ओम श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ओम श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ओम श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ओम श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ओम श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ओम श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ओम श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ओम श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ओम श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ओम श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ओम श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ओम श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ओम श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ओम श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ओम श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ओम श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ओम श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी। एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। ॐ श्रीं द्रीं वटवासिनी यक्षकुल प्रसूते वटयक्षिणी एहि एहि स्वाहा। यदि इस जप से आपको मन की शांति, ऊर्जा और देवी की कृपा का अनुभव हुआ हो तो इस वीडियो को लाइक करें, अपने प्रियजनों के साथ साझा करें और कमेंट में लिखें जय वटवासिनी यक्षिणी माता, ताकि देवी का आशीर्वाद आपसे सदैव जुड़ा रहे। चैनल दिव्य शक्तियाँ को सब्सक्राइब करें। अगली साधना के साथ हम फिर मिलेंगे। ओम शांति।